राखी। हरि ओम नमो नमः। गंगा तरंग रमणीय जटा कलापम गौरी निरंतर विभूषित वाम भागम नारायण प्रियमनंगमदापहारम वाराणसी पुरपतिम भज विश्वनाथम। संस्कृता मे भवेद वाणी संस्कृतं मे भवेद मनः संस्कृता मे भवेद संस्कृतो मे भवेद कायः संस्कृतं मम जीवनम्। संस्कृत दिवसस्य शुभे अवसरे समवेतान् गौरीशंकर स्नातकोत्तर संस्कृत महाविद्यालयस्य प्राचार्यवर्यान् सर्वान् आदरणीयान् अध्यापकान् अत्र समवेतान् अन्यांश्च सर्वान् श्रोतॄन् सादरं प्रणम्य संस्कृत दिवसस्य शुभकामनाः प्रयच्छामि। महतः सौभाग्यस्य अयम् अवसरः यत् वयं संस्कृत दिवसावसरे अद्य फेसबुक माध्यमेन मुखपृष्ठ माध्यमेन सर्वे समवेताः संस्कृत मातुः वन्दनं कुर्मः चिन्तनं कुर्मः। संस्कृत मातुः चिन्तनं नाम न केवलम् एकस्याः भाषाया एव चिन्तनम् अपितु सनातन संस्कृतेः स्मरणं पूजनं वंदनम सम्माननम च वर्तते। संस्कृतं केवलम एका भाषा एव नास्ति अन्य भाषावत् इति अस्माभिः विज्ञेयं सर्वैः। यतोहि अन्याः याः भाषाः सन्ति ताः केवलं भाषाः, तत्र केवलं सामान्य ज्ञानं सूचनात्मकं ज्ञानं दीयते, परंतु संस्कृतं तु सर्वज्ञान परिपूर्णं वर्तते। धर्मार्थ काम मोक्ष चतुर्विध पुरुषार्थ सिद्धि संस्कृत भाषायां विद्यते प्रतिपाद्यते। अतएव संस्कृत भाषा न केवलम् एकस्य राष्ट्रस्यापि भाषा वक्तुं शक्यते। यद्यपि भाषेयं भारतवर्ष समुद्भूता भारतवर्षस्य प्राणभूता भारतवर्षस्य सर्वस्वभूता विद्यते, किन्तु केवलं भारतवर्षस्यैव इयं भाषा इति वक्तुं न शक्यते। सर्वोऽपि मानवः सर्वेऽपि विश्वजनाः संस्कृतभाषायाः अधिकारिणः सेवकाः उपासकाः भवितुम् अर्हन्ति। इयं विशेषता वर्तते। यतोहि ज्ञानं सर्वेषां कृते सुलभं भवति। सर्वैः ज्ञानम् इष्यते, ज्ञानं च अत्रैव वर्तते। बहवः वैदेशिकाः शोपेनहावर गेटे मैक्स मूलर प्रभृतयः संस्कृत साधनां कृतवन्तः। ग्रिफिथ महोदयः संस्कृत महाविद्यालये इदानीं संस्कृत संपूर्णानंद विश्वविद्यालयः वर्तते। पूर्वं महाविद्यालयः आसीत्, तत्रैव ग्रिफिथ महोदयः प्राचार्यः आसीत्। स वाल्मीकि रामायणस्य अनुवादं कृतवान्। तेन प्रभावितो भूत्वा स तत्र लिखितवान्। तत्र लिखितं वर्तते संपूर्णानंदे, द्रष्टुं शक्यते। तमसा तटकोकिलेन यच्चरितं कूजितमूर्जितं हरेः तदिहैव निषीदता सुखं ग्रिफिथेनात्मगिराप्यगीयत इति तत्र लिखितं वर्तते। एवं रीत्या
विश्वजनाः संस्कृतस्य सेवकाः सन्ति। अत्र तावत् अस्माभिः भारतीयैकता साधकं संस्कृतम् इति विषये विशेषेण वक्तव्यं वर्तते। अयं विषयः यद्यपि सनातनः तथापि अस्य विषयस्य समुद्भावकाः वर्तन्ते आचार्याः वासुदेव द्विवेदी शास्त्री महोदयाः, सार्वभौम संस्कृत प्रचार संस्थानस्य संस्थापकाः। तै इदम् उद्घोषितं भारतीयैकता साधकं संस्कृतं भारतीयत्वसंपादकं संस्कृतं ज्ञानपुञ्जप्रभादर्शकं संस्कृतं सर्वदानन्दसन्दोहदं संस्कृतम् इति तेषाम् उक्ति वर्तते। त्यागसन्तोषसेवाव्रतं संस्कृतं विश्वकल्याणनिष्ठायुतं संस्कृतं सत्पथप्रेरणादायकं संस्कृतं पूर्वजानां यशस्मारकं संस्कृतं सोऽहमस्मीति निश्चायकं संस्कृतं तं तदेवेति संगायकं संस्कृतं एकमेवाद्वयं बोधकं संस्कृतं सर्वदा सत्यसंशोधकं संस्कृतं शब्दलालित्यलीलावनं संस्कृतं चारुमाधुर्यधारागृहं संस्कृतं विश्वचेतश्चमत्कारकं संस्कृतं पूर्वजानां यशस्मारकं संस्कृतं भारतीयैकता साधकं संस्कृतं भारतीयत्वसंपादकं संस्कृतं ज्ञानपुञ्जप्रभादर्शकं संस्कृतं सर्वदानन्दसन्दोहदं संस्कृतम् एवं विधम गीतं तैरचितम् आसीत्। कियत् गाम्भीर्यम् अत्र वर्तते गीते। भारतस्य एकता, भारतीयैकता। भारतं नाम भा इति ज्ञानप्रकाशः, भादीप्तौ तत्र रतं भवति भारतं। भादीप्तौ इत्यत्र यत् रतं भवति तदेव भारतं नाम्ना विज्ञायते। कश्मीरात् आरभ्य कन्याकुमारी यावत् वर्तमाना या भूमि वर्तते सा एव भूमि इदानीं भारत नाम्ना विज्ञायते, परिचीयते। हिमालयात् समारभ्य यावत् बिन्दुसरोवरं तं देवनिर्मितं स्थानं हिन्दुस्थानं बुधुर्बुधाः एवं विधानि कथनानि आयान्ति। तर्हि तत्र अस्मिन् भारते वर्षे वर्तमानकालिके किं वर्तते? दक्षिणप्रदेशः वर्तते, दाक्षिणात्याः सन्ति, तमिळ्नाडुप्रदेशः वर्तते, केरलाप्रदेशः वर्तते, महाराष्ट्रप्रदेशः वर्तते, सौराष्ट्रप्रदेशः वर्तते, गुर्जरप्रदेशः इति, एवं च उत्तरप्रदेशः, बंगप्रदेशः, हिमाचलप्रदेशः, उत्तराखण्डः, मणिपुरप्रदेशः, अन्तिमे भागे अरुणाचलं, सिक्किम, जम्मूकश्मीर इत्यादिभिः प्रदेशैः युक्तः यः देशः, मुख्यो देशः स एव भारतदेशः। तत्र वर्तमाना संस्कृति भारतीया संस्कृति। तस्य एकता साधकं संस्कृतं। कथम एकता साध्यते? तर्हि अस्माभिः द्रष्टव्यं। कश्मीरात् आरभ्य कन्याकुमारी पर्यन्तं भ्रमितव्यं। तत्रत्याः भाषाः द्रष्टव्याः, केरलभाषा द्रष्टव्या, जम्मूकश्मीरभाषा द्रष्टव्या। तासु तासु भाषासु संस्कृतप्रभावस्य अध्ययनं करणीयं। यदि एवं क्रियते तर्हि अस्माभिः प्राप्तुं शक्यते यत् सर्वासु भाषासु संस्कृतप्रभावः विद्यते। तमिलभाषायां किञ्चित् न्यूनं स्यात्, तत्रापि गुप्तरूपेण प्रभावः वर्तते, परन्तु अन्याः याः भाषाः सन्ति
सर्वत्र 60% शब्दाः संस्कृतस्य साक्षात् तत्र उपलभ्यन्ते। मलयालम भाषायां भवतु, महाराष्ट्र भाषायां भवतु, बंग भाषायां वा भवतु, ओडिया भाषायां वा भवतु। तर्हि एतस्य किं तात्पर्यं? संस्कृत भाषा ज्ञानं विना कस्यापि भारतीय भाषाया पूर्णं ज्ञानं भवितुं नार्हति इति वक्तुं शक्यते। सिन्धी केनापि विदुषा उक्तं, तेनैव विदुषा द्विवेदी महोदयेन। सिंधी, हिंदी या आसामी, उड़िया या बंगाली हो, गुजराती, गुरुमुखी, मराठी, पाली या गोरखाली हो। गोरखाली इत्युक्ते नेपाली भाषा भवति। संस्कृत से ही मिला सभी को गौरव आज महान है। संस्कृत से ही ये सब पाती अब भी जीवन दान है। यदि संस्कृत भाषा न भवेत् तर्हि एतासु भाषासु यत् शब्द सामर्थ्यं भवति, शब्दकोश वृद्धि भवति, व्याकरण नियमा भवन्ति, तत्र तथा सामर्थ्यं न भविष्यति। सर्वेपि नियमाः संस्कृताधारिताः, प्रकृतिप्रत्ययः नियमाः संस्कृताश्रिताः सर्वत्र वर्तन्ते। यदि संस्कृतस्य ज्ञानम् अस्ति तर्हि सारल्येन बंगभाषापि ज्ञातुं शक्यते, नेपाली भाषापि ज्ञातुं शक्यते, उड़िया भाषापि ज्ञातुं शक्यते स्वल्पेनैव परिश्रमेण। यदि कोऽपि संस्कृतं जानाति चेत्। न केवलम् एतावदेव, अहं तु दृष्टवान् या तिब्बत भाषा वर्तते, या भोट भाषा नाम्ना ज्ञायते तिब्बत भाषा, तत्रापि संस्कृतस्य प्रभावः वर्तते। साक्षात् अस्माभिः द्रष्टुं न शक्यते, परन्तु सूक्ष्मदृष्ट्या तत्र यदि दृश्येत तदा अस्माभिः ज्ञातुं शक्येत। तिब्बत भाषायामपि संस्कृत प्रभावः वर्तते, भूटान भाषायामपि संस्कृत प्रभावः वर्तते। एवं रीत्या भाषा दृष्ट्या सर्वत्र भारते वर्षे संस्कृतस्य तत्र मातृत्वं सिद्ध्यति। अतः भारतीय एकता, भाषा दृष्ट्या एकता साधकं संस्कृतं वर्तते। एवमेव धर्म दृष्ट्यापि ये धर्माः भारते वर्षे चलन्ति, मूलधर्माः अत्रत्याः, न वैदेशिकाः धर्माः, अपि तु भारतवर्ष समुद्भूताः वैदिकाः, बौद्धाः, जैनाः, तत्शाखा प्रशाखाश्च अन्ये एपि सन्ति। सिख धर्मादयः, आर्य समाजादयः एकेपि सन्ति। तत्र सर्वत्र संस्कृतस्य प्रभावः वर्तते। बौद्ध ग्रन्थाः संस्कृते, जैन ग्रन्थाः संस्कृते, सिख धर्मानुयायिनोपि तत्र संस्कृतम् उपासते, सम्यक् रूपेण सम्मानं कुर्वते। बहवः साधवः तत्र निर्मल संप्रदायानुयायिनः भवन्ति। सिख संप्रदायीया एव उदासीन संप्रदायानुयायिनः भवन्ति। अपरे तत्र नामधारी संप्रदायानुयायिनः सन्ति। बहवः एवं विधाः सन्ति ये संस्कृतं सेवन्ते, संस्कृतं सेवमाना दृश्यन्ते। एवञ्च अन्येपि ये केचन नवीना धर्मा संप्रदायाश्च सन्ति, ते सर्वे साक्षात् परंपराया वा संस्कृतसम्बद्धाः सन्ति। तर्हि एतेन किं ज्ञायते? भारतीयैकता साधकं किं? संस्कृतम्। भारतीयैकता साधकं राजनीतिप्रभृतिकम् अन्यत् न, अपि तु संस्कृतम्। कश्मीरेपि श्रूयते गंगे च यमुने चैव गोदावरी सरस्वती नर्मदे सिंधु कावेरी जलेस्मिन् सन्निधिं कुरु। हिमालयेपि श्रूयते अयं श्लोकः। दक्षिण भारतेपि श्रूयते। सर्वत्र गंगा स्तुति श्रूयते, गंगा महिमा दृश्यते। तर्हि एवं रीत्या संस्कृत भाषया सर्वं भारतं, भारतवर्षं सर्वं एक सूत्रे निबद्धं वर्तते प्राचीन शास्त्रेषु। दुर्गम कश्मीरो देशः
इति प्राचीनशास्त्रे इदानीं प्रश्नः आयाति कश्मीरः भारतस्य अंगं वर्तते न वा इति प्रश्नः आयाति बारंबारम्। अस्माभिः तत्र ग्रन्थेषु दृश्यते कश्मीरशैव दर्शनं, शैव दर्शनस्य उद्गमस्थली वर्तते। तत्र वैष्णव संप्रदायस्यापि कश्मीर देशे तत्र स्थिति आसीत्। बहवः ग्रन्थाः तत्र रामानुजस्वामिवर्याः कश्मीरदेशं गताः इति इतिहासग्रन्थेषु लभ्यते। तथाविधः विद्वांसः कश्मीरदेशे आसन् प्राचीनकाले। यदा मुस्लिमानां जन्म एव नासीत् तदा कश्मीरदेशः एवं विधः शास्त्रसंरक्षकरूपेण प्रसिद्धः आसीत्। उपनयनकाले तत्र एकः श्लोकः उच्यते। देशान्तरप्रकरणे माता वदति दुर्गमः कश्मीरो देशः दुर्गमश्च हिमालयः दुर्गमा गुरुसेवा च देश देशे च दुर्गमम्। दुर्गमता वर्तते, अतः त्वया गृहं विहाय अध्ययनार्थं दूरे न गन्तव्यम्। एवं रीत्या पितरौ तत्र बालकं बोधयतः। बालकः कथयति अहं काशीं गमिष्यामि, अहं कश्मीरं गमिष्यामि। तर्हि दुर्गमः कश्मीरो देशः। विचारयन्तु, यदि कश्मीरेण सह सम्बन्धः न भविष्यत् तर्हि कश्मीरस्य उल्लेखः तत्र कथम् आगमिष्यत्। कथनस्य तात्पर्यम् एवं वर्तते यत् संस्कृतभाषया एव सर्वोऽपि देशः सर्वमपि राष्ट्रम् एकसूत्रे निबद्धं वर्तते। माता भूमिः पुत्रोऽहं पृथिव्याः। इदानीं जनाः कथयन्ति भारत माता की जय इति हिन्द्यां श्रूयते। कुतः शिक्षा प्राप्ता? भारत माता की जय इति केन शिक्षितं? तर्हि वेदः शिक्षयति माता भूमिः पुत्रोऽहं पृथिव्याः। इयं भूमि अस्माकं माता वर्तते, अत्रैव अस्माकं जन्म जायते, इयं भूपूज्या वर्तते इति संस्कृतं शिक्षयति अस्मान्। अतएव संस्कृतं भारतीयैकता साधकं वर्तते। एवं रूपेण सर्वमस्तिष्क संस्कारकं संस्कृतं। सर्वत्र सर्वेषां मस्तिष्के यद् ज्ञानं वर्तते तदपि संस्कृतं ददाति। सर्वभूतैकता कारकं संस्कृतं। विश्वं भवत्येकनीडम् इति केन शिक्षितं? विश्वं भवत्येकनीडम् इदं सर्वं विश्वम् एकं गृहम् अस्ति। नीडम् इति गृहं। पक्षिणां गृहं नीडम् उच्यते, अत्र मनुष्याणां गृहं नीडम् इति पदेन ग्राह्यं। तर्हि विश्वं भवत्येकनीडम् वसुधैव कुटुम्बकम्। मा भ्राता भ्रातरं दीक्षन् मा स्वसारमुत स्वसा सम्यञ्च सुब्रता भूत्वा वाचं वदत भद्रया। सम्यक रूपेण वाणी प्रयोगः कर्तव्यः, द्वेषः न कर्तव्यः इति मानसिक रूपेणापि अखंडता साधकं संस्कृतं वर्तते। भौतिक रूपेण अखंडता साधनं, पुनश्च यदि मानसिक रूपेण अखंडता साधनं न भविष्यति तदा केवलं भौतिक रूपेण अखंडता साधनेन लाभो न भविष्यति। यतोहि मानसिक विभेदाः भविष्यन्ति। अहम एतत् प्रदेशीयः, अहम एतत् प्रदेशीयः, अहम एतत् भाषाभाषी, अहम एतस्य संप्रदायस्य अनुयायी, अहम एतत् धर्मस्य अनुयायी। एवं रीत्या परस्परं विभेदाः भविष्यन्ति। तत्र सर्वेषु ऐक्यमपि स्थापयति संस्कृतं। संस्कृतं वदति एकं सत् विप्राः बहुधा वदन्ति। विप्राः ज्ञानिनः, विद्वांसः, विमर्शकर्तारः बहुधा अनेक रूपेण तस्य तत्त्वस्य वर्णनं कुर्वन्ति। तत्त्वम् एकमेव वर्तते, तस्य वर्णनं पृथक् पृथक् रूपेण जनै क्रियते। यो यो यां यां तनुं भक्तः श्रद्धयार्चितुमिच्छति तस्य तस्याचलां श्रद्धां तामेव विदधाम्यहम् इति भगवान् कृष्णः वदति। तत्र निषेधः नास्ति।
कस्यापि पूजनं करोतु तत्रैव सिद्धिं प्रयच्छामि इति संदेशः वर्तते भारतीयायाः संस्कृते वैदिकसंस्कृतेः वसुधैव कुटुम्बकम् इति उपासनपरायाः संस्कृते एवं विधा संदेशः वर्तते। अतएव एकता साधकं भवति। अनेकतास्वपि एकता जायते। यतो हि बाह्यदृष्ट्या यदि अस्माभिः दृश्यते तर्हि अनेकत्वं दृश्यते। भाषाभेदाः सन्ति, धर्मभेदाः सन्ति, सम्प्रदायभेदाः सन्ति, भोजनपानादीनां विभेदाः सन्ति, सीमा विवादाः अपि सन्ति तत्र तत्र, परन्तु मूलं तत्त्वं वेदेषु सर्वेषां श्रद्धा। दक्षिणभारतेपि वेदानां पाठः, उत्तरभारतेपि वेदानां पाठः। तत् अन्ये ये अवशिष्टाः सन्ति तेषां बौद्धधर्ममाध्यमेन विनियोगः जायते। जैनधर्ममाध्यमेनापि जनाः समवेताः भवन्ति। अनेके सन्तजनाः अपि संयोजनं कुर्वन्ति समाजस्य। तर्हि एवं रीत्या सर्वत्र तत्र एकतायाः तत्र विचारः क्रियते। तत्र मूलं संस्कृतं वर्तते इति अस्माभिः विज्ञेयं वर्तते। संस्कृतदिवसावसरे संस्कृतदिवसस्य पालनं तदैव श्रेयस्करं भविष्यति यदा वयम् एतत् तत्त्वं जानीमः, ज्ञात्वा च अन्यान् बोधयितुं समर्था भवेम। नो चेत् केवलं संस्कृतम् इति कर्मकाण्डभाषा, केवलं पंडितभाषा, केवलं ब्राह्मणभाषा संस्कृतम् एवमेव जनाः वदन्ति संस्कृतं कठिनम्, एवमपि जनाः वदन्ति संस्कृतं कठिनमपि नास्ति। संस्कृतं केवलम् एकस्य देशस्य, धर्मस्य, संप्रदायस्य, जातेः, स्थानस्य भाषा नास्ति। संस्कृत को कुछ कठिन समझकर जो पढ़ने से डरते हैं वे और कौन सा भारी, वे आगे और कौन सा भारी कठिन काम कर सकते हैं। फिर संस्कृत तो बहुत सरल है, इसे कठिन बतलाना अपनी ना समझी है भारी, या यह एक बहाना। जिस भाषा की ऋषि मुनियों ने भागीरथी बहाई, जिस निधि की रक्षा में अपनी सारी आयु बिताई, उनके कुल की ही यह देखो कैसी करुण कहानी। जहाँ सिंधु था आज वहाँ पर, आज वहीं पर नहीं बिंदु भर पानी। एक बार भी तो दोहरा दो अब भी यह इतिहास, फिर से इस उजड़े मधुबन में लहराए मधुमास। कंठ कंठ से सामगान का तान मधुर फिर फूटे, अब से ऋषिकुल में सुरवाणी का मृदु तार न टूटे। एवं विधा भावना वर्तन्ते। जानाति विविधा भाषा, जानाति विविधा कलाः, आत्मानं नैव जानाति यो न जानाति संस्कृतम्। यदि संस्कृतस्य ज्ञानं नास्ति तर्हि अन्यासां बहूनां भाषाणां ज्ञाने सत्यपि आत्मबोधः न जायते। आत्मबोधार्थं संस्कृतज्ञानम् आवश्यकम्। आत्मानं नैव जानाति यो न जानाति संस्कृतम्। अधीतान्य भाषा केनापि विदुषा कथितम् अन्य भाषा अधीता प्रतिष्ठा अपि लब्धा, प्रभूतं नु प्राप्तं धनं भाग्य योगात् धनम अपि प्राप्तं, परंतु कृतं देववाणी परम नो मनश्चेत ततो जीवनम निष्फलम नैव शंका। तस्य जीवनम निष्फलम एव गतम शंका नास्ति। कृते स्नान संधे कृता देव पूजा, कृतं सत्तपः संस्कृतं दान कार्यम सर्वं करोति, परंतु कृतं देववाणी परम नो मनश्चेत ततो जीवनम निष्फलम नैव शंका। अतः विशेषेण भारतीयैः, अतः भारतीयैः समय सर्वमेतत् विचार्यैव चित्ते प्रतिज्ञा विधेया। संस्कृत दिवसावसरे
सर्वै भवद्भिः प्रतिज्ञा विधेया सदा देववाणी परम नो मनः स्यात् करिष्यामहे रक्षणं संस्कृतस्य करिष्यामहे रक्षणं संस्कृतेश्च। पुनश्च एतत् अस्माभिः अग्रे किंचित् विचारणीयम् अस्ति। यदि नो संस्कृता दृष्टि, यदि नो संस्कृतं मनः, यदि नो संस्कृता वाणी, संस्कृताध्ययनेन किम्? केवलं भाषायाः अध्ययनं क्रियते, अस्माकं दृष्टिः संस्कृता नास्ति, शुद्धा नास्ति, परिष्कृता नास्ति, अस्माकं मनः संस्कृतं नास्ति, मनसि बहवः दोषाः राजन्ते वा, मनः निर्मलं नास्ति, मनसः निर्मलता नास्ति, वाण्याः निर्मलता नास्ति। यदि नो संस्कृता वाणी, सम्यक् वाणी नोच्यते, अपशब्द प्रयोगः क्रियते, तदा संस्कृताध्ययनेन किं को लाभो भविष्यति? केवलं संस्कृतभाषाध्ययनेन। संस्कृतम् इति सम्यक् कृतं, संस्कृतं परिष्कृतं, सर्वविध दोषरहिता, व्याकरणादि दोषरहिता, सम्यक् रूपेण सुपरिष्कृता या भाषा, सा एव संस्कृत भाषा वर्तते। तर्हि केवलं भाषामधीत्य अस्माभिः अन्यत्र तत्र संस्कृतत्वं नाश्रीयते, तर्हि लाभो नास्ति। संस्कृतभाषायाः ज्ञानमपि स्यात्, अस्माकं वाणी अपि संस्कृता स्यात्, मनः अपि संस्कृतं स्यात्, चित्तम् अपि संस्कृतं स्यात्, तदा लाभः भविष्यति। अतएव पूर्वम् अस्माभिः निगदितं संस्कृता मे भवेत् वाणी, मे मम वाणी संस्कृता भवेत्, मम मनः संस्कृतं भवेत्, मम कायः अपि संस्कृतं भवेत्, मम जीवनम् अपि संस्कृतं भवेत् इति अस्माकं तात्पर्यं वर्तते। एतदर्थम् अहं सर्वां भवतः तत्र बौद्धविद्यालयीयान् प्रार्थये। यतोहि जौनपुरमण्डले भवतां महाविद्यालयः सम्यक् रूपेण कार्यं करोति, बहवः विषयाः तत्र अध्याप्यन्ते, भवनानि अपि सुन्दराणि सन्ति, पूर्वप्राचार्य महोदयः अपि अतीव सम्यक् कार्यं कृतवान् अस्ति। तेन महोदयेन सह अस्माकं मेलनम् अपि जातं। भवतां विद्यालयं विलोक्य तत्र मनसि हर्षः जायते। तर्हि संस्कृतविद्यालयेन कीदृशेन भाव्यम् इति भवद्भिः विचारणीयं। संस्कृतमयं वातावरणं भवेत्, सर्वेपि छात्राः योग्याः भवेयुः, संस्कृतभाषायाः व्यवहारः तत्र परिसरे भवेत्। यदि प्राचार्य महोदयः एवं एषिष्यति, इच्छां करिष्यति, तदा अवश्यं सफलता भविष्यति। संस्कृतदिवसस्य इदमेव प्रयोजनं भविष्यति। यदि भवतां विद्यालय परिसरे पठन्तः छात्राः परस्परं संस्कृतभाषया भाषन्ते, व्यवहरन्ति, अध्यापकाः अपि संस्कृतमाध्यमेन, सरलसंस्कृतमाध्यमेन तत्र अध्यापयन्ति, पठन्ति, पाठयन्ति, कार्यक्रमाः विधीयन्ते, संस्कृतशास्त्राणां तत्त्वम् आदाय जनेषु तत्र विस्तारः क्रियते, प्रसार्यते। तेन संस्कृतभाषायाः कल्याणं न, भवतां कल्याणं भविष्यति। संस्कृतभाषाश्रयेण अस्माकं कल्याणं भविष्यति। संस्कृतभाषा तो दिव्या वर्तते, आदौ वेदमयी दिव्या, यतः सर्वा प्रवृत्तयः अनादिनिधना नित्या वाग् उत्सृष्टा स्वयं भुवा स्वप्रभावेण संस्कृतभाषा स्वयमेव जीविष्यति भूतले। न वयं पठिष्यामः तर्हि वैदेशिकाः पठिष्यन्ति, परवर्ती काले अत्रैव आगत्य ते शिक्षयिष्यन्ति अस्मान् अपि। संस्कृतभाषा समाप्ता न भविष्यति, परन्तु एतत् अस्माकं कृते दौर्भाग्यं भविष्यति, महत् दौर्भाग्यं भविष्यति। एतत् संस्कृतज्ञानार्थम् अपि वयं तत्र वैदेशिकान् आह्वयामः, अत्र कोऽपि शिक्षकः न लप्स्यते। इयं स्थितिः आगमिष्यति शनैः शनैः। यदि वयं जागरूकाः न भवामः,
यादृशी परीक्षा प्रणाली प्रचलति यथा अध्यापन शैथिल्यम इदानीं दृश्यते यथा समस्या दृश्यते इदानीं सा स्थिति आगमिष्यति। अतः भवन्तः प्राचार्य महोदयाः प्रथमे वयसि वर्तमानाः युवानः सन्ति। भवतः अहं प्रार्थये यद् भवन्तः चेष्टां कुर्वन्तु। अहं तु सहयोगार्थं तत्परोऽस्मि यावत् शरीरं विद्यते। यदि भवान् कथयिष्यति तदा अहं तत्र भवतां विद्यालयेपि आगत्य तत्र संस्कृतसम्भाषणशिबिरस्य व्यवस्थामपि कारयितुं वयं शक्नुमः। संस्कृतशिबिरस्य व्यवस्था भवेत्, तत्र अस्माभिः कार्यं करणीयं, प्रचारः अपि करणीयः इतस्ततः। प्रचारविषये तु भवन्तः दक्षाः सन्ति, प्रचारं कुर्वन्ति, परन्तु अस्माकं तत्र यथा हिन्दीभाषायाम् उच्यते चेत् ठोस कार्यक्रमः भवेत्, मूलकार्यक्रमः भवेत्। यथा अहं परह्यः पाणिनिमहाविद्यालये गतवान्। काश्याम् एव पाणिनिकन्यामहाविद्यालयः वर्तते। तत्परिसरे तत्र गत्वैव अनुभूयते यत् अयं संस्कृतमहाविद्यालयः वर्तते, परिसरं संस्कृतमयं वर्तते। सर्वाः बालिकाः तत्र संस्कृतं भाषमाणाः दृश्यन्ते। सर्वास्वपि प्रतियोगितासु काश्यां तत्रत्याः बालिकाः एव स्थानं लभन्ते इति अस्माभिः दृश्यते। काश्यां पाणिनिकन्या महाविद्यालयः तथाविधः काश्याम् एक एव महाविद्यालयः तथा वर्तते यत्र अयोग्याः गच्छन्ति योग्याः भवन्ति। तर्हि अस्माभिः अपि तथा करणीयं, प्रचारः अपि करणीयः। यदि वयं योग्याः भविष्यामः, अस्माकं छात्राः योग्याः भविष्यन्ति, प्रतियोगी परीक्षासु सर्वत्र तेषां स्थानम् आगमिष्यति, तदा संस्कृतस्य स्वयमेव प्रतिष्ठा भविष्यति। भारते राष्ट्रे शासनमपि स्वयमेव स्वीकरिष्यति। केवलं प्रमाणपत्रग्रहणेन संस्कृतस्य सम्मानवृद्धिर्नैव भविष्यति यदि अस्माभिः चिन्तनीयं वर्तते। सर्वैः प्राचार्यैः सम्भूय इदं चिन्तनीयं। वयमपि चिन्तयन्तः स्मः। समस्या अस्माकं पार्श्वेपि वर्तते। एवं नास्ति यत् अहं विश्वविद्यालये अस्मि अतः अत्र समस्या न सन्ति। अत्रापि बहवः समस्याः सन्ति। समस्याक्रान्ता वयं वर्तामहे, संस्कृतसमाजे वर्तमानाः सर्वेपि। तथापि अस्माभिः यतितव्यं, यतनीयम् एव किमपि करणार्थम् इति अस्माकं वर्तते विचारः। अतः संस्कृतदिवसावसरे गतवर्षेपि भवद्भिः बहवः कार्यक्रमाः तत्र अहं मन्ये मिशन शक्ति कार्य ये कार्यक्रमाः तत्र इतः विश्वविद्यालयतः प्रेष्यन्ते। तेषु कार्यक्रमेषु भवद्भिः सम्यक् रूपेण भागः गृह्यते इति मोदस्य विषयः वर्तते, प्रसन्नतायाः विषयः वर्तते। इदानीम् उत्तरप्रदेश सर्वकारस्य एकः कार्यक्रमः समागतः वर्तते, मिशन शक्ति इति, मातृशक्ति मिशन शक्ति इति। पूर्वमपि कार्यं कृतं, तर्हि इदानीमपि कर्तव्यं। महिलानाम् अधिकारविषये, महिलानां सुरक्षाविषये, महिलानां शिक्षाविषये स्वस्वविद्यालये कार्याणि करणीयानि सन्ति। अहं सर्वं विवरणं पश्चात् प्रेषयिष्यामि, यतोहि अहमेव नियुक्तः अस्मि संस्कृतविश्वविद्यालये मिशन शक्ति इति। अन्येपि तत्र अन्याः अपि बहवः तत्र सन्ति। एवं विधाः विषयभूताः तत्र एक भारत श्रेष्ठ भारत, एकं भारतं श्रेष्ठ भारतम् एकः विषयः अन्यः वर्तते। तद्वारा अपि अस्माभिः किञ्चित् कर्तुं शक्यते। एक भारत श्रेष्ठ भारत एवं च मिशन शक्ति इति मातृत्व विषये अमृत महोत्सवः इदानीं भारत सर्वकारेण प्रचाल्यमानः वर्तते। कदाचित् अमृत महोत्सवम् आश्रित्य, कदाचित् नवीन शिक्षा नीतिम् आश्रित्य, कदाचित् महिला विषये आश्रित्य, कदाचित् छात्राणां संस्कृत शिक्षा विषये
विषयम् आश्रित्य बहवः कार्यक्रमाः अस्माभिः प्रतिमासं चालयितुं शक्यन्ते। एतेन अस्माकम् अपि लाभः भविष्यति। तत्र भारतस्य एकता साधने संस्कृतम् एव हेतुभूतं वर्तते इति केवलम् अहम् अत्र विषय अस्ति एतदर्थं प्रतिपादनं न करोमि। एतत् परमसत्यं वर्तते। वैदिकराष्ट्रवादः वेदेषु अस्माभिः दृश्यते चेत् राष्ट्रस्य तत्र रूपरेखा वेदे अस्माभिः द्रष्टुं शक्यते। तत्र शोधकार्यं कृतं वर्तते। एकेन शिव आचार्य महोदयेन शोधकार्यं कृतम् आसीत् वैदिकराष्ट्रवादः इति गुवाहाटी विश्वविद्यालयतः प्राय 40 वर्षपूर्वं मम पार्श्वे ग्रन्थः वर्तते। वैदिकराष्ट्रवादः कथं भवति, कथं राष्ट्रस्य सञ्चालनं भवति, अर्थतन्त्रस्य व्यवस्था कीदृशी भवेत्। चाणक्यस्य अर्थशास्त्रम् इदानीमपि कौटिल्य अर्थनीति वर्तते। 64 कलानां वर्णनं विद्यते। आयुर्वेदशास्त्रं विद्यते। कापि न्यूनता नास्ति। क्षरणं जातं कालप्रभावात्, अस्माकम् औदासीन्य कारणात्, वैदेशिकानाम् आक्रमणकारणात्, पराधीनता कारणात् अस्माभिः तत्र स्वगौरवं विस्मृतं वर्तते। अतः अस्माभिः पुनः सम्भूय संस्कृतस्य रक्षार्थं चेष्टा करणीया। यतोहि अस्माभिः गौरवपूर्वकम् एतद् वक्तुं शक्यते। यतोहि यत्र यत्र वयं गच्छामः तत्र तत्र वक्तुं शक्यते। अहं तु प्रायः भारतस्य बहुषु प्रदेशेषु अहं भ्रमणं कृतवान्। अहं तत्र तत्र दृष्टवान् तत्र तत्र संस्कृतस्य प्रभावः वर्तते। तत्र तत्र विद्वांसः सन्ति। ते सर्वेपि विद्वांसः महाराष्ट्रविद्वद्भिः संस्कृतस्य रक्षार्थं बहु कार्यं कृतं वर्तते। यदि अस्माभिः प्राचीनग्रन्थाः दृश्यन्ते तर्हि बहवः ग्रन्थाः महाराष्ट्रीयैः विद्वद्भिः तत्र निर्मिताः सन्ति, लिखिताः सन्ति। व्यवहारिकरूपेण कार्यं कृतं। बङ्गदेशीयैः विद्वद्भिः, पश्चिमबङ्गदेशीयैः विद्वद्भिः बहु कार्यं कृतम्। एवमेव नेपालदेशे विद्वद्भिः बहु कार्यं कृतं वर्तते संस्कृतजनैः। इदानीमपि बहु कार्यं क्रियमाणं वर्तते। तत्रापि संस्कृतस्य जनाः सन्ति नेपालराष्ट्रे इदानीम्, अतः एव नेपालराष्ट्रं जीवति। नो चेत् तस्य राष्ट्रस्य जीवनं भविष्यति न वा इति वक्तुं न शक्यते। परन्तु संस्कृतजनाः तत्र नेपालराष्ट्रं रक्षितुं पूर्वतः पश्चिमं यावत् यतमानाः सन्ति, कार्यं कुर्वाणाः सन्ति। सर्वेपि एकीभूय कार्यं कुर्वन्तः सन्ति। तर्हि कथनस्य तात्पर्यं किं? यत्र यत्र संस्कृतं तत्र तत्र अहिंसा, यत्र यत्र संस्कृतं तत्र तत्र धर्मचिन्तनं, यत्र यत्र संस्कृतं तत्र तत्र दया, तत्र तत्र मैत्री, धृति क्षमा दमोस्तेयं शौचमिन्द्रिय निग्रह, धीर्विद्या सत्यमक्रोधो दशकं धर्मलक्षणम् इति शिक्षयति संस्कृतम्। अतः एव अस्माभिः विश्वासपूर्वकं संस्कृतम् उपास्यं, संस्कृतं सेवनीयं, छात्राः शिक्षणीयाः, समये समये एवं विधाः कार्यक्रमाः प्रचालनीयाः। न केवलं संस्कृतदिवसे अपितु सर्वदा एव चिन्तनं करणीयं। यतोहि विश्वविद्यालये कुलपतिः भवति तर्हि महाविद्यालयस्य कुलपतिः भवति प्राचार्यः। बहवः प्राचार्याः साधनहीनाः सन्ति, परन्तु अस्माकं जौनपुरस्य प्राचार्यः साधनहीनोपि नास्ति। इयं कथा वर्तते। तत्र बहूनि साधनानि सन्ति, तस्य पार्श्वे उपार्जनव्यवस्था अपि वर्तते। दारिद्र्यं तत्र नास्ति, चिन्तनमपि तत्र वर्तते। अतः एव अहं भवन्तम् अभिनन्दामि। सम्यक् रूपेण भवान् कार्यं करोतु। अन्येपि प्राचार्याः भवतः अनुगमनं कुर्वन्तु। येनैव प्रकारेण अस्माकं संस्कृतं वर्धतां, संस्कृतिर्वर्धतां। यतोहि अस्मिन् काले ते एव जीविष्यन्ति ये सक्रियाः भूत्वा देशकालपरिस्थितिं विज्ञाय ये चलितुं समर्थाः भवन्ति। तेषामेव जीवनं सुरक्षितं भवति। नो चेत् अतीव भयावह कालः वर्तते। बहवः जनाः विधर्मीयाः तत्र आक्रमणं कुर्वन्तः सन्ति। तत्र अस्माभिः सर्वे सावधानै भाव्यं। स्वशिक्षणपरस्परम् अधीतिबोधाचरणप्रचारणैः
पूर्वम अध्ययनं कर्तव्यं, बोधः कर्तव्य, आचरणं कर्तव्यं, तदनन्तरं प्रचारार्थम् अस्माभिः यतनीयं वर्तते। बहूनि कार्याणि अवशिष्टानि सन्ति, यतोहि बहु समयः मया गृहीतः, यतोहि बहु अधिकम् उच्यते, तदा तत्र बोद्धुम् अपि काठिन्यं भवति। तर्हि स्वल्पं वक्तव्यं। तर्हि अस्मिन् अपि वक्तव्ये बहवः विषयाः समागताः। साररूपेण अहम् एतदेव वक्तुम् इच्छामि यत् भारतराष्ट्रमिदं संस्कृतभाषया रक्षितं वर्तते, सुरक्षितं वर्तते। कस्यापि नेतुः पार्श्वे एतत् सामर्थ्यं नास्ति स भारतस्य एकीकरणं कुर्यात्। यदि संस्कृतं न भवति, सनातनसंस्कृतिः न भवति, धर्मः न भवति, तदा एते नेतारः यत् एतस्य श्रेयः गृह्णन्ति, यद् अहम् एतत् कृतवान्, अहम् एतत् कृतवान्, एते श्रेयोग्रहणं कुर्वन्ति केवलं, परन्तु संस्कृतं तत्र मूलरूपेण वर्तते। अतएव भारतस्य एकता अखण्डता च वर्तते। यदि संस्कृतं न भविष्यति तदा भारतस्य एकता सुरक्षिता न भविष्यति इति मम वक्तव्यस्य निष्कर्षः वर्तते, सारांशः वर्तते। एभिरेव वचोभिः यतोहि बहवः कार्यक्रमाः अद्य प्रातःकालतः एव जायमानाः सन्ति, एवं च सायङ्कालेपि मया पुनः 6:15 विश्वविद्यालयस्य पक्षतः संस्कृतदिवसावसरे तत्र वक्तव्यं वर्तते। शैथिल्यमपि आगतम् अस्ति किञ्चित्, अतः एभिरेव वचोभिः सर्वान् भवतः महाविद्यालयीय प्राचार्य प्रभृतीन् सर्वान् श्रोतॄन् सादरं प्रणम्य विरमामि। जयतु भारतं, जयतु संस्कृतं। सर्वेभ्यो नमो नमः। संस्कृतदिवसस्य सर्वेभ्यः शुभाशयाः। हर हर महादेव।